देवाय सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्दभाग्यं जनानां नम्राणां सन्निधत्ते सततमपि पुरैसैरनभ्यर्थितानभि अर्थान् कामानजस्रं विदरसि परमानन्दसान्द्रां गतिं च इत्थं निशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं शक्रवाडी द्रुममभिलषति व्यर्थम् अर्तिव्रजोऽयं सूर्यस्पर्धि किरीटमूर्ध्वतिलगत् प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमाद्रहसिदोल्लासं सुनासापुडं गण्डोद्यन्मकराभकुण्डलयुगं कण्डोज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यकारपटल श्रीवत्सदि प्रम्भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्गीद श्रीमद्बाहुचतुष्कसङ्गदगदा शङ्गारि पङ्गेरुकां काञ्चित् काञ्चन काञ्चिलाञ्चिलदलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् पडन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणकदाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमददे पादतुलसी परिक्राणे क्राणं श्रवणमपि ते चारुचरिते श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द दशकं 49 वृन्दावनप्रवेशम् भवत्प्रभावा विदुराहि गोपाः तरुप्रपातादिकमत्र गोष्ठे अहेतुम् उत्पादगणं विशङ्क्य प्रयातुमन्यत्र मनोविधेनुः तत्रोपनन्दाभिदगोपवर्यः जगौ भवत्प्रेरणयैव नूनम् इदः प्रतीच्यां विपिनं मनोज्ञं वृन्दावनं नाम विराजदीति बृहद्वनं तत् खलु नन्दमुख्याः विधाय गौष्ठीन् अनमदक्षणेन त्वदन्वितत्वज्जननीनिविष्टगरिष्ठयानानुगदा विचेलुः अनो मनोज्ञध्वनिधेनुपालीकुरप्राणादादरदो वधूभिः भवद्विनोदालपिताक्षराणि प्रपीयनाज्ञायदमार्गदैर्घ्यं निरीक्ष्य वृन्दावनम् ईशनन्द प्रसूनकुन्दप्रमुखद्रुमौखम् अमोददाशाद्वलसान्द्रलक्ष्म्या हरिन्मणिकुट्टिम् अपुष्टशोभम् नवागनिर्व्यूढनिवासभेदेषु अशेषगोपेषु सुखासितेषु वनश्रियं गोपिशिशोरपाळी विमिश्रितपर्यगलोकथास्त्वम् अरालमार्गागदनिर्मलापां मराळकूजाकृतनर्मलापां निरन्तरस्मेरसरोजवक्त्रां कलिन्दकन्यां समलोकयस्त्वं मयूरकेकाशदलोभनीयं मयूकमाला शबलं मणीनां विरिञ्जलोकस्पृशमुच्चशृङ्गैः गिरिं च गोवर्धनमैक्षतास्त्वं समं तदो गोपकुमारगैस्त्वं समं ददो यत्र वनान्दमागाः ततस्ततस्तां कुटिलामपश्यः कलिन्दजां राघवतीमिवायिकां तदा विदेस्मिन् विपिने पशव्ये समुत्सुको वत्सगणप्रचारे चरन् सरामोदकुमारकैस्त्वं समीरगेकादिवपाहिरोगात् श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते. Thank you.